अथ प्रथमोऽध्यायः। ओम प्रथमचरित्रस्य बर्माऋषि महाकाली देवता गायत्री छंद नंदा शक्ति रक्तदंतिका बीजम अग्निस्तत्त्वं ऋग्वेद स्वरूपं श्री महाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः ध्यानम्। ओम खड्गं चक्रगदेषु च पपर्घं शूलम्भुशून्यं शिरः शङ्खं संदधतीं करैस्त्रिनयनं सर्वाङ्गभूषावृतं नीलाश्मद्युतिमस्य पाददशकं सेवे महाकालिकम् यमस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम्। ओम नमश्चण्डिकायै। ओम ऐं मार्कण्डेय उवाचः। श्रावणेश्वरतनयो यमनो कथयतेष्टम निशामये तदुत्पत्तिं विस्तराद्गदतो मम महामायनुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः श्रावणेस्तनयो रवे सुरुचिस्य अन्तरे पूर्वचैत्रवंशसमुद्भवः सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजापुत्राणि बहुरसन् बभूवुः शत्रवो भूपा कोलाविद्वेषिणस्ततः तस्य तैरभवद्युद्धमतिपर्वतदण्डिनः न्यूनैरपि शतैर्युद्धे कोलाविद्वेषिभिर्जितः ततः स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तसमभागस्तैस्तथा प्रबलारिभिः अमात्यैर्बलिभिः दुष्टैः दुर्बलस्य दुरात्मभिः कोशबलं चापहृतं तत्रापि स्वपुरे ततो मृगया व्यजेन हतः सौम्ये स भूपतिः एकाकी हैमारुह्य जगाम गहनं वनम् सतत्राश्रमद्राक्षे द्विजवर्यस्य मेधस प्रशान्तश्चापदाः किरणः मनुष्योपशोभितम् तस्य कचिंशकालं च मुनिना तेन सत्कृता इतश्चेतस्य विचारस्तस्मिन् मुनिबलाश्रमे स्वचिन्तयितदा तत्र ममत्वाकृष्टचेतन मत्पूर्वं पालितं पूर्वं मया हीनं पुरं हितत् मद्विरतैर्सद्विरतैः धर्मतः पाल्यते न वा न जाने सप्रधानो मे सुरास्ति सदा मदः मम वैरिवशं यतः कान्भोगानुपलस्यते यममानुगतं नित्यं प्रसादधनभोजनैः अनुवृत्तिध्रुवं तेद्धं कुर्वन्त्यन्न महीभृतम् असम्यग्व्यशिलस्तैः कुर्वद्भिः सततं व्ययम् सञ्चितं स्वतिदुःखेन क्षयं कोशो गमिष्यति एतश्चान्यस्तसततं चिन्तयामास पार्थिव तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्शस सपुष्टस्तेन कस्तुम्बो हेतुश्चागमनेत्रकः शशोक इव कस्मत्त्वं दुर्मना इव लक्षसे इत्यकर्णवचस्तस्य भूपते प्रणयोदितं प्रत्युवाच शतं वैश्य पश्रया वनतो नृपं वैश्य उवाच समाधिर्नाम वैश्यो हमुत्पन्नधन्याकुले पुत्रदारनिरतश्च धनलोभादसाधुभिः विनश्च धनैदारै पुत्ररादाय मे धनं वनमभ्यगतो दुःखे निरतश्चाप्तबन्धुभिः सोऽहं न व्यदे पुत्राणां कुशलाकुशलात्मिकं प्रवृत्तेषु जनानां च दारुणं तत्र संस्थितः किं नु तेषां कृच्छेमं मच्छेमं किं नु साम्प्रतं कथं ते किं नु सद्विरता दुर्विरता किं नु मे सुतः राजुवाच यौनिरष्टभवा लुब्धै पुत्रदारादिभिर्धनैः तेषु किं भवतः स्नेहः मनुबन्नाति मानसं वैश्य उवाचः एवमेतद्यथा अप्राह भवानस्मद्गतं वचः किं करोमि न वदनाति मम निष्ठुरतां मनः यैषन्त्यज्य पितृस्नेहः धनलुब्धै निराकृतः पतिशोचनहार्दं च हार्दिते स्वेव मे मनः किमेतन्नभिजानामि न मानन् जानन्नपि महामतेः यत्परमापरणं चित्तं विगुणेष्यपि बन्धुषु तेषां कीर्तिमिनिश्वासो धौम्यस्य च जायते करोमि किं यन्न मनस्तेषु पीडितेषु निष्ठुरम्। मार्कण्डेय उवाचः ततस्तौ समितौ विप्रौ तं मुनिसमुपस्थितौ तत्किमेतन्महाभाग यन्मोहो ज्ञानिनो समाधिर्नां वैश्योतौ शत पार्थिव सत्तम कीर्ता तु तव यथा न्यायं यथाहं तेन संविदम् उपविष्टौ कथा काश्चिच्चक्रतो वैश्य पार्थिवौ। राजोवाच भगवस्तमहं प्रष्टुमिच्छमेकं वदस्व तत् दुःखाय यन्मे मनसः शोचन्ताय तदम्मिनः मम त्वं कथराज्यस्य राज्यङ्गस्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिषत्तमः अयं च निकृतं पुत्र दारैर्विरतैस्तथोज्जितः सुजनेन च शक्तस्तस्तेषु हार्दि तथाप्यति एवमेष तथाहं च द्वौप्यत्यन्तं दुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्यमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि
ममास्येच भवत्वेषा विवेकानन्दस्य मूढता। ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तुविषयकोचरे विषयश्च महाभागा यति चैव पृथक् पृथक् दिवान्दा प्राणिनः केचिद्दत्र बन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजा सत्ते किं तु तेन हि केवलम् एतो हि केन सर्वे पशुपञ्चे मृगादयः ज्ञानं च तन्मनुष्याणाम् एतेषां मृगपक्षिणाम् मनुष्याणां च एतेषां तुल्यमन्य तथो भयोः ज्ञानेऽपि सति पश्यैतान् तत्पतङ्गात् स वचञ्चुषु कणमोक्षते तन्मोहयमाननपि क्षुधः मानुषा मनुजा व्याघ्रः साविलासः सुतान् परतिः लोभात् प्रत्युपकाराय नन्नुतान् किं न पश्यति तथापि ममता वर्ते मोहगर्ते निपातितः महामाया प्रभावेण संसारस्थितिकारिणः तन्नत्र विस्मयकार्यो योगनिद्रा जगत्पते महामाया हरेश्चैषा तया सम्मोहिते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हिंसा बलादाकृष्यमोहाय महामाया परेच्छति तया विसृजते विश्वं जगति तच्चराचरं सैषा प्रसन्ना वरदा निर्णं भवति मुक्तये सा विद्या परमा भुक्ते हेतुभूता सनातनी संसारबन्ध हेतुश्च शैव सर्वेश्वरेश्वरी राजोवाच भगवन् कायिषा देवी महामायेति यं भवान् बर्विति कथमुत्पन्ना सा कर्म्याश्च च किं द्विजः यत्पर्वाच सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वस्वर्तुमिच्छामि ततो ब्रह्मविदाम्बरः ऋषिर्वाच नित्यैव स जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्ति बहुधा श्रुता मम देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेषि तदा लोके सा नित्यप्रभिधीयते योगनिद्रा यदा विष्णु जगते कारणविकृते आश्चर्यस्य समभजत् कल्पान्ते भगवान् प्रभो तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटवौ विश्वकर्णमलद्भूतौ हन्तु ब्राह्मणमुद्धतौ सनाभिकमले विष्णु स्थितो ब्रह्म प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ परशुत्वं च जनार्दनम् तुष्टावयोगनिद्रां तामेकाग्रहृदय स्थितः विबोधनार्थाय हरेर्नेत्रकृतालयं विश्वस्य जगद्धात्री स्थितिसंहारकारिणीं निद्रा भगवतीं विष्णुरतुला तेजसा प्रभो ब्रह्मवाच त्वं सोहा त्वं सुधा त्वं हि वषट्कारासुरात्मिका सुधा त्वमक्षरे नित्य तिर्धामात्रात्मिका स्थितः अर्धमात्रा स्थिता नित्या येनुचार्य विशेषतः त्वमेव सन्न सावित्री त्वं देवी जननी परा त्वयितद्धायते विश्वं त्वयितत्सृज्यते जगत् त्वयितत्पाल्यते देवी त्वमस्यन्ति च सर्वदा विसृष्टौ सृष्टिरूपां त्वं स्थितिरूपं च पालने तथा समृद्धिरूपान्ते जगतस्य जगन्मया महाविद्या महामाया महामेधा महास्मृति महामोहा च भगवती महादेवी महासुरी प्रकृतिस्थं च सर्वस्य गुणत्रय विभाविनी कालरात्रि महारात्रि मोहरात्रिश्च दारुणः तुम श्रेष्ठम ईश्वरी तुम ऋतुम बुद्धिबोधलक्षण लज्जा पुष्टि तथा तुष्टि तुम शांति क्षांतिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शंखिनी चापिणी बाणाभूषिणी परिघायुधः सौम्य सौम्यतरा शेष सौम्य व्यस्तति सुंदरी परापरणं परम त्वमेव परमेश्वरी यश्च किंचित क्वचित वस्तु सद्वाखिलात्मिके तस्य सर्वस्य शक्ति साप्तम किं स्तूयसे तदः ये तुय जगत् स्रष्टा जगत्पात्यति यो जगत् सोऽपि निद्रावशंनीतः कष्ट्वा स्तोतुमीहेश्वरं विष्णुशरीरग्रहणा मामीशान एव च कारितास्ते तुस्तस्त्वा कष्टतु शक्तिमान् भवेत् सा त्वमित्थं प्रभावैः शैरुदारे देवी संस्तुता मोहयेत दुराधर्षा वसुरौ मधुकैटवौ पर्वतं च जगत्स्वामी नियतामच्युतो लघु बोधश्च कृतामस्य हन्तुमेतौ महासुरौ ऋषिर्वाच एवं स्तुत तदा देवी तामसी तत्र वेदसा विष्णुपर्वधनार्थाय निहन्तो मधुकैटवौ नेत्रस्य नासिका बाहु हृदये व्यस्ततो रस निर्गमे दर्शने तस्थो ब्रह्मणो व्यक्तजन्मन उक्तस्थौ तु जगन्नाथस्तया मुक्तो जनार्दन एकारणवे हिंसेन ततः स ददृशे ततौ मधुकैटवधुरात्मन वतिवीर्य पराक्रमौ कुर्दरक्तक्षणावत्तुं ब्रह्मणा जनितो धमौ समुत्थाय ततस्ताभ्यं युयुधे भगवान् हरे पञ्चवर्षसहस्राणि बाहुपहरण विभुः तावप्यति बलोन्मत्तो महामाया विमोहितौ उक्तवन्तौ परस्मत्तो विरेतामिति केशवं श्रीभगवानुवाच भवेतामद्मे तुष्टो मम बद्ध्याभुवावपि किमन्येन वरेणात्र एतावद्दिम्पृतं मम ऋषिर्वाचहं वञ्चिताभ्यमिति तदा सर्वमापमयं जगत् सर्वमापोमयं जगत् विलोक्यताभ्यगदितो भगवान् कमलेक्षण आवं जहि नेत्रोर्वे सलिलेन परिप्लुता ऋषिर्वाच
तसेच तुक्ता भगवता शंखचक्रगदाभिर्ता कृत्वा चक्रणवैच्छिन्ये जगणे शिरसि तयो एवमेष समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभामस्य दिव्यस्तु भूयं शृण्वदामि ते ऐं ओम इति श्री मार्कण्डेय पुराणे श्रावणिक मनन्तरे देवीमात्म्य मधुकैटववधू नाम प्रथमोऽध्याय। हरे नमः। अथ द्वितीय अध्यायः। मध्यम चरित्रस्य विष्णु ऋषि महालक्ष्मी देवता उष्णिक छंद शाकंभरी शक्ति दुर्गा बीजम वायुस्तत्वम यजुर्वेद स्वरूपम श्री महालक्ष्मी प्रीत्यर्थ मध्यम चरित्र जपि विनियोग ध्यानम अच्छस्त्रक्षपरशं गदेषु कुलिशं पद्मं धनुष्कुण्डिकं दण्डं शक्तिमसिं च चर्मजलजं घण्टासुराभाजनं शूलं पाशसुदर्शने च दतिं हस्ते प्रसन्नाननं सेवे शैलभमरदिनीमिह महालक्ष्मी सरोजस्थितम्। ॐ ह्रीं ऋषिर्वाचः देवासुरमवोधुर्दं पूर्णमब्दशतं पुरः पूर्णमब्दशतं पुरः महिषेषुराणामधिपे देवानां च पुरन्दरेः तत्रासुरे महावीर्ये दैवसैन्यं पराजितं जित्वा च सकलान् देवान् इन्द्रो भुन्महिषासुर ततः पराजिता देवा पद्मयोनि प्रजापतिं पुरस्कृतगतास्तत्र यत्रेषा गरुडध्वजौ एताभिरतं तयस्तद्वन्महिषासुरचेष्टितं तिर्दशा कथयामासुरदेवाविव विस्तरं सुरेन्द्राङ्गनिरन्दूनं यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठतिः स्वर्गान्निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्यः महिषेण दुरात्मनः एतद्वा कथितं सर्वममरारि विचेष्टितं शरणं प्रपन्नास्मो वदस्स्य विचिन्तताम् इत्थं निशम्य देवानां वचंसि मधुसूदन चकार कोपं सम्भुश्च बिल्कुटे कुटिलाननौ ततोऽतिकपपूर्णस्य चक्रणौ वदना तथा निश्चक्राम महतेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीना शरीरतः निर्गता सुमहत्तेज तच्चक्यं समगच्छता अतीव तेजसा कूटं ज्वलन्तमिव पर्वतं ददृशुष्टशुरास्तत्र ज्वालाव्यक्तदिगन्तरम् अतुलततेज सर्वदेव शरीरजम् एकस्थं तदहुन्नारी व्यक्तलोकत्रयं त्विषा यदभूच्छं भवस्तेजस्तेन जायज तन्मुखं यमेन चाभुन्केशा बाहवो विष्णुतेजसः सौम्येन स्तनयोर्युग्मः मध्यचैद्रेणचा भवद्वारुणेन च जङ्गरुन्नीतमस्तेजसा भुवः वर्मणस्तेजसा पादौ तदङ्गुल्यर्कतेजसः वसुना चकाराङ्गुल्ये कौबेरेण च नासिकः तस्य स्तुदन्तसम्भूतात् प्रजापत्येन तेजसा नयना तीर्थं जज्ञः तथा पावकतेजसा गुरौ च सौम्यस्तेजः सर्वणायुनिलास्य च अन्येषां चैव देवानां सम्भवस्तेजसा शिवा ततः समस्तदेवानां तेजोराशि समुद्भवं ताम्बिलोकमुदं प्रापुरमरा महिषारिदा शूलं शूलाभिनिष्कृष्य ददौ तस्य पिनाकदर्क्षु चक्रं च दत्तवान् कृष्ण समुत्पाद्य सुचक्रत शङ्खं च वरुणशक्ति ददौ तस्य हुतासन मारुतो दत्तवाश्चापं बाणपूर्णे तथैषुधे वज्रमिद्रं समुत्पाद्य कुलिशादमराधिप ददौ तस्य सहस्राश्च घण्टमैरावदात् गजात् कालदण्डाथमोदन्नं पाशं चामुपतिर्ददौ प्रजापतिश्चाच्माला ददौ वर्मकमण्डलं समस्तरोमकूपेषु निजरस्मिन् दिवाकरः कालश्च दत्तवान् खड्गं तस्य चर्म च निर्मलं क्षीरोदश्चमलं हारं मजरी च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषुः नूपुरौ विमलौ तद्वद् ग्रवेया कमलोत्तमम् अङ्गुलीयकरत्नानि समस्ताशुङ्गुलीषितः विश्वकर्म ददौ तस्य परशुं चाति निर्मलम् अस्त्रन्येकरूपाणि तथा वेद्यं च दंशनम् अम्लान पङ्कजं बालं शिरस्यूरस्य चापरम् अददज्जलधिष्ठस्य पङ्कजं चातिशोभनम् हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददाव शून्यशूराय पानपात्रं धनाधिपस्य शस्त्र सर्वनागेषु महामाणि विभूषितं नागहार ददौ तस्य धत्तेय पृथिवीमिमम् अन्यैरपि सुरैः देवैः भूषणैरायुधस्तथा सम्मानितेन नादोच्चैः शाटाः समूहुमुहुः तस्य नादेन घोरेण कृष्णमापुरितं नभः अमयेताति महता प्रतिशब्दो महानभूत् चुक्षुभु सकलालोका समुद्राश्च चकम्पिरे चचाल वसुधाच्चेलु सकलाश्च महीधरा जयति देवाश्च मुदा तामुच सिंहवाहिनीं तुष्टिभुर्मुनयश्चैनं भक्तिनं रात्ममूर्तय दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यमुमरारय सन्नद्वाखिल सन्न्यस्ते समस्तस्थुरुदायुता आकिमेतदिति क्रोधादावस्य महिषासुर अभ्यधात्तं शब्दमस्य शैरसुरैवृता शब्ददर्श ततो देवी व्याप्तलोकत्रयं तुषा पादक्रान्तेन तभुवं किरीटोल्लिखितं वरं क्षोभितास्य स पातालं धनुर्जनि सुनेन ताम्
दिशभुजसहस्रेण समन्ताद्व्यपसः स्थितं ततः प्रवृत्ते युद्धं तया देव्या सुरद्विषं शस्त्रास्त्रै बहुधा भुक्तैरादिपीतदिगन्तरं महिषासुरसेनानी चिक्षुराख्यो महासुर युधेश्चामरश्चान्ये चतुरङ्गबलान्वितः रथनामयुते षड्भिरुदग्राख्यो महासुर वैद्यतायुतानां च सहस्रेण महाहनो पञ्चाशद्भिश्चनियुतैरशिलो महासुर अयुतानां शतैः षड्भिर्वास्कलोरुयुधे रणे गजवाजिसहस्रौघैरनेकैः परिवारितैः बिरतो रथनं कोट्यं च बिरते तस्मिन् तु युद्धे तस्मिन् न युध्यता बिडालाख्ययुतानां च पञ्चाशद्भिरथायुतैः युधे समुखे तत्र रथानां परिवारिता अन्ये च तत्र युतसु रथानागः बिरता युधे समुखे दिव्या स तत्र महासुरा कोटिकोटिसहस्रस्तु रथानां दन्तिनां तथा अयानां च बिरतो युद्धे तत्राभून् महिषासुरा तोमलयो निन्दिपालैश्च शक्तिभूर्मुशलैस्तथा युधे सम्मुखे दिव्या खड्गै परशुपट्टिशै केचिच्च चिक्षिपुः शक्तिः केचिस्पाशस्तथा परे देवी खड्गपरायरस्तु तेतां हंसु परचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिकः लीलैव परचिच्छेदा निजशस्त्रर्षवर्षिणि अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मुमोचासुरदेयेषु शस्त्राण्यस्त्राणि च शरे सोऽपि कुरुतशटो दिव्यवाहनकेसरी चचारासुरसैन्येषु वनस्यैव हुतासना निःश्वसन् मुमुचे यश्च युध्यमानरणिम्बिका त एव सद्यसम्भूता गणाशतसहस्रश युयुधुस्ते परशुभिर्बिन्दिपालाशुपट्टिशै नाशयन्तु सुरगणं देवीशक्त्युपबिर्भितौ अबाधयन्त पट्टाहन् गणासङ्गस्तथा परे मृदंगास्तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतसु निजगान महासुरान् पातयामाश्चैवान्यान् घण्टासून विमोहितान् असुरान् भुवि पाशेन बद्ध्वा कर्षयत् केचिद्विधकृतास्तीक्ष्णे खड्गपाशैस्तथा परे विपोथिता निपातेन गदया भुवि सेरते वेमुश्च केचिदुर्धैरा मुसलेन वृषं हता केचिन्निपतिता भूमौ भिन्नाशूलेन वक्षसि नरन्तरखरौघेण किल्ता केचिद्रणादिरे सेनानुकारेण प्राणान् मुमुचुशिलदशार्दनः केशाश्चिद्भावच्छिन्ना छिन्नगिरिवास्तथा परे शिरंसि पेतुरन्येषां मन्यमध्ये विदारिता विच्छिन्नजङ्गस्तु परे पेतुरोर्वा महासुरा एकबाहुवच्छितरणे केचिद्देवद्विधा कृता छिन्नेऽपि चान्य शिरसि पतिता पुनरुत्थितः कबन्धायुधेभ्यः गृहीता परमायुधा न निर्तुश्चापरे तत्र युद्धे तुरीलायशीलता कबन्धाच्छिन्न शिरसा खड्गशक्तुष्टिपाणया तिष्ठ तिष्ठति वा सन्तो देवी मन्ये महासुरा पातितैरथनागाश्वैरसुरश्च वसुन्धरा अगम्या साभव तत्र यत्राभूत्समहारणा शोणितोगमानद्दप्मा सदस्तत्र परशुश्रुभो मध्ये चासुरसैन्यस्य वारणासुरवादिनं क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्यच्छेयमेथा वह्निस्तृणदारु महाचयं स च सिंहमानवादमोत्सृजन्धुतकेसरः शरीरे मलारेणामशुनिव विचिन्वते दिव्या गणेशतस्तत्रं कृतं युद्धं महासुरैः तथैषां ततुषुर्देव्या पुष्पवृष्टिमुचोदिभिः ओमिति श्रीमार्कण्डेय पुराणे सावर्णिकमनन्तरे देवी महात्म्ये महिषासुरसैन्यवधो नाम द्वितीयोऽध्यायः। हरे नमः। अथ तृतीयोऽध्यायः। ध्यानम्। उद्धतभानुसहस्रकान्तिमरुणक्षौमशिरोमालिकम् रक्तालिप्तपयोधरं जपवटीं विद्यामभीतिं वरम् हस्ताब्जैदहतीं त्रिनेत्रविलसत् भक्त्रारविन्दश्रियं देवी बद्धहिमं सुरत्नमुकुटं वन्देरविन्दस्थितम् ओं ऋषिर्वाच निहन्यमाण तत्सैन्यं महोलोके महासुरा सेनानीचित्सुरा कोपादयो यद्दुमथाम्बिकां सदैवी शरवर्षेण बवर्ष समरेशुरा यथा मेरुगिरे शृङ्गं त्वयवर्षेण तो यदा तस्य चित्त ततो देवी लीलैव शरत्करान् जघान तुरगान् बाणैयन्तारं च युवाजिनम् चिच्छेदा च धनुषद्धो ध्वजं चातिसमुच्छितं बिभ्यत चैव गात्रेषु छिन्नधन्वनमाशुगै सच्छिन्नधन्वीरथो हतस्सो हतसारथि अभ्यधावत तं देवी खड्गचर्मधरो शूरः सिंहमात्यखड्गेण तीक्ष्णधारेण मूर्धनि आजघानभुजे सभ्ये देवीमप्येति वेगवान् तस्य खड्गपूजं प्राप्य पफाला निर्पनन्दन ततो जग्राह शूलं स कोपादर्णलोचन चिक्षेप च ततस्तस्तु भद्रकाल्यं महासुरा जाज्जुल्यमान तेजोभिराविबिम्बमिवाम्बरात् दृष्ट्वा तदा पतञ्शूलं देवीशूलममुञ्चत तत्शूलं स तदा तेन नीतं स च महासुरा अति तस्मिन् महावीर्ये महिषस्य च मुपतौ आजगाम गजारूढश्चामरशिल्दशार्दनः सोऽपि शक्तिमुमोचा स देव्यस्तामम्बिकादुर्तम् हुङ्काराभीतां भूमौ पातयामास निष्प्रभं भग्नं शक्तिं निपतितं दृष्ट्वा क्रोधसमन्वितः
चिक्षेप चामरशूलं बाणैस्तदपि साक्षिणत् ततः सिंहसमुत्पत्ते गजकुम्भन्तरे स्थितः बाहुयुद्धेन युयुधे तेन च श्रीदशारिणः युध्यमानो ततस्तोस्तु तस्मन्नागन्महि गतौ युयुधातिष्ठिसम्रब्धौ महारैरतिदारुणै ततो वेगात्खमुत्पत्ते निपत्ते च मृगारेण करप्रहारेण शिरश्चामरस्य पृथक् कृतम् उद्गरश्चरणे दिव्यः शिलापृच्छदेवीर्हतः दन्तमुष्टितलश्चैव करालश्च निपातितः देवी कुण्डगदापाते चूर्णयामाश्चोद्धतं बाष्कलं भिन्दिपालेन बाणैस्ताम्रं तथान्धकम् उग्रास्य मुग्रवीर्यं च तथैव च महाहनं त्रिनेत्रा चतुर्शूलेन जगन परमेश्वरे बिडालस्य शिनकायात् पातयामास वै शिरा दुर्धरा दुर्मुखा चोभौ शरण्येयमक्षयम् एवं संचयमाणे तु स्वसैन्ये महिषासुरा माहिषीणस्वरूपेण त्रासयामास तान् गणान् काश्चित् तुण्डप्रहारेण खुरश्च तथा परान् लाङ्गुलास्ताडितास्तान्य शृङ्गाभ्यं च विदारितन् वेगेन काश्चिदपरान्नादेन भ्रमणेन च निःश्वासपवनेन पातयामास भूतले निपात्य च परमथानिकमभ्यधावत सोऽसुरा सीमं हन्तुं महादिव्यं कोपं चक्रे ततम्बिका सोऽपि कोपान् महावीर्ये खूलछूणमहितल शृङ्गाभ्यं च पर्वतानुच्चाचिचेपचननाथचः वेगभर्मणविच्छूणा महितस्य व्यशिर्यतः लाङ्गुलेन हतश्चाब्धि प्लावयमास्सर्वतः धृतशृङ्गविभिन्नश्च खण्डं खण्डं युहिर्धनः श्वासानिलास्तशतशो निपेतुर्नवशो चला इति कुर्दशमादमातः मापतन्तं महासुरं दृष्ट्वा सा चण्डिकां कोपं तद्वदाय तदा करोत् साचित्वा तस्य वैपासं तम्बुवन्दमहासुरं तत्यजमायिषं रूपं स्वविवर्धो महामृधे ततो सिंहभवत्सद्यो यावत् तस्मिका शिरश्छिन्नति तावत् पुरुषः खड्गपाणिरदृश्यत तत एवासु पुरुषं देवी चिच्छद सायके तं खड्गचर्मणं सार्धं ततः स उन्महागजः करेण च महासिंहं तं च कर्षजगर्जत कर्षितस्तु करं देवी खड्गेन निरकृन्तत ततो महासुरो भूयो मायिषं वपुरास्थितः तथैव क्षोभयामास तरलोक्यं सचराचरं ततः कुण्डजगन्माता चण्डिकापानमुत्तमं पपौ पुनश्चैव सारुणलोचना नर्दचासुरस्योऽपि बलवीर्यमदद्दत विषणाद्यं च चिक्षेप चण्डिकापर्तिभूधरन् साततान् प्रतिहस्तेन चूर्णयन्ति शरोत्कलै उवाच तं मदद्धूतमुखरागकुलाक्षरं देव्य उवाच गर्ज गर्जक्षणं मूढ मधु यावत् पिबाम्यहं मयि त्वयि तत्रैव गर्जिष्यन्ते सुदेवतः ऋषिरुवाचः एवमुक्ता समुत्पत्ते सारुणातं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् ततः स विपदाक्रान्तस्तया निजमुखा ततः अर्धनिष्क्रान्त एवासीत् दिव्यवीर्येण संवृतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिनो दिव्य शिरश्चित्वा निपातितः ततो हाहाकृतं सर्वं दैत्यसैन्येन नाशयत् परर्ष परं जग्मु सकला देवतागणा तुष्टपुष्टसुरा देवी सह दिव्यै महर्षिभिः जगुर्गन्धर्वपतयेन नियुक्तोऽप्सरो गणा ओम इति श्रीमार्कण्डेय पुराणे श्रावणिके मन्वन्तरे देवी महात्म्ये महिषासुरवध नाम तृतीयोऽध्यायः। हरे नमः। अथ चतुर्थोऽध्यायः। ध्यानम्। कालाभ्रमं कटाक्षैररिकुलभैरं मौलिवन्यन्दुरेखं शङ्खं चक्रं कृपाणं त्रिशूलमपि करैरुद्वहन्तीं त्रिनेत्रं सिंहस्कन्धाधिरूढं त्रिभुवनमखिलं तेजसां पूरयन्तीं ध्यायेद्दुर्गं जयेख्यं त्रिदशपरिवृतं सेवितं सिद्धिकामी। ॐ ऋषिरुवाच शक्रादयासुरगणा निहतेति वीर्या तस्मिन् दुरात्मनि सुरारिवले च देव्या तां तुष्टवोपणतिनम्रशिरोधरं सा वाग्भिपरर्षपुलकोद्गमचारुदेहा देव्यया ततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्या भक्तान् तस्मै विदधातु शुभानिशानः यस्या प्रभावमतुलं भगवानन्तो वर्महरश्च नहि भक्तुमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभवयस्य मतिं करोतु या श्री स्वयं सुकृतिनं भुवनेषु लक्ष्मी पापत्मनं कृतधियं हृदयेषु बुद्धि शरदं शतं कुलजन पर्वस्य लज्जा तं तं न तस्म परिपालय देवि विश्वं किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चातिवीर्यमसुरक्षकारि भूरि किं चासु चरितानि तवाद्भुतानि
सर्वेषु देवसुरदेवगणादिकेषु हेतु समस्तजगतां तरुणापि दोषै न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदं सभूतमभ्यकृता हि परमं प्रकृतिस्तमाध्या यस्य समस्तसुरतां समुदीरणेन तृप्तिपर्यन्ति सकलेषु मखेषु देवी सोहासि वै पितृगणस्य च तृप्तिहेतुरुच्चार्यसे त्वमत एव जनैः सुधा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वम् अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारै मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषै न ज्ञायसे हरिं विद्यासि सा भगवती परमा हि देवी शब्दात्मिकं सुमलर्गजुषं निधानम् मुद्गीतरम्यपदपाठवतं तु शमनं देवी त्रयी भगवती भवभावनाया वार्ता च सर्वजगतां परमात्रिहन्त्री मेधासि देवी विद्याखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौरसंगा श्रीकैटभारिहृदयैककृताधिवासा गौरी त्वमेव शशिमौलिकृता प्रतिष्ठा ईषत्सहासमलं परिपूर्णचन्द्रं बिम्बानुकारि कनकोत्तमकान्तिकान्तम् अत्यद्भुतं परितमातरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं बिर्कुटीकरालमुद्धच्च शङ्खसदृशच्छमियज्ञश्रद्धा प्राणन्मुमोच महिषास्तदतीव चित्रम् कैर्जिर्व्यतिः कुपितान्तकदर्शनेन दैवी प्रसीद परमा भवती भवाय सद्यो विनाशस्कोपवती कुलानि विज्ञातमेतदधुनैव वेदस्तमेतन्नीतं बलं सुविपुलं महिषासुरस्य तेषां मतं जनपदेषु धनानि तेषां यशासि न च सीदति धर्मवर्ग तन्यस्तैवं निवृत्तात्मजमृतधारा येषां सदाभ्युदयदा भवति प्रसन्ना धर्मेण देवी सकलानि सदैव कर्माण्यत्यादृतं प्रतिदिनं सुकृती करोति स्वर्गं पर्यति च ततो भवति प्रसादा लोकत्रयेऽपि फलदा ननु देवी तेन दुर्गे स्मृता रशिवीतिमशेषजन्तु स्वस्थ स्मृता मतिमति वसुवं ददासि दारिद्र्यदुःखभयहारिणिकात्तुदन्या सर्वोपकारकरणाय सदार्थचित्ता ये विरहते जगतुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापं संग्राममृतमधिगम्य दिवं पर्यन्तु मत्वेति नूनमहितान् विनिहंसि देवी दृष्टैव किं न भवति प्रकरोति भस्म सर्वासुरा नरसियेत्परिणोषि शस्त्रं लोकान् पर्यन्तु रिपवोऽपि हि शस्त्रपूता इत्थं मतिर्भवति सुपितेति साध्वे खड्गा प्रभा निकर विस्फुरणस्तथोग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणां यन्नागतां विलयमं सुमदेन्दुखण्डं योग्याननं तव विलोकयेतं तदेतत् दुर्वृत्तवृत्तशमनं तव देवि शीलम् रूपं तथैतदविचिन्त्यमतुल्यमन्यै वीर्यं च हन्ति तदेव पराक्रमाणां वैरिष्यपि प्रकटितैव दया त्वयेत्थं केनोपमा भवति तस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्र चित्ते कृपा समरनिष्ठुरतां च दृष्ट्वा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातत्वया समरमूर्धनि तेऽपि हत्वा नीतादिवं रिपुगणा भयमप्यपास्तामस्माकमुन्मदसुरारिभवं नमस्ते शूलेन पायिनो देवी पायि खड्गेन चाम्बिके घण्टाशूलेन पाहि चापज्यनि शुनेन च प्राच्यं रक्षपलृच्छं च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्य तथेश्वरिः सौम्येनि यानि रूपाणि त्रैलोक्ये विचरन्ति ते येनि चात्यर्थघोराणि तैरक्षास्मस्तथा भुवम् खड्गशूलगदादीनि यानि चास्त्राणि त्र्यम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः ऋषिरुवाच एवं स्तुतासुरैः दिव्यै कुसुमै नन्दनोद्भवै अर्चितां जगतां धात्रीं गन्धा तथा गन्धानुलेपनै भक्तः समस्ततिलदशै दिव्यै धूपस्तुधूपितः प्रसादसुमुखी समस्तान् प्रणतान् सुरान्
दिव्य उवाच विरतां तिलदशं सर्वे यदस्मात्विवाञ्छितं दिवाऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदा नियतः शत्रुरस्माकं महिषासुर यदि चापि वरोदीयस्तु अस्माकं महेश्वरी सस्मृता सस्मृता त्वं नो हिंसथा परमापदः यश्च मर्तिष्ठवैरेभिस्त्वं तुष्यते मलाननेः तस्य वितर्धि विभवै धनदारादिसम्पदं बिल्दयस्मत्प्रसन्नात्वं भवेथा सर्वदाम्बिके ऋषिर्वाच इति परिषदिता देवै जगतोत्थितात्मना तथोक्ता भद्रकाली बहुअन्तर्हिता नृप इत्यतत्कथितं भूपं सम्भूता स यथा पुरः देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी पुनश्च गौरीदेहात् सा समुद्भूता यथा भवत् वदाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयो रक्षणाय च लोकानां देवानामुपकारिणी तच्चिन्नस्व मया ख्यातं यथावत् कथयामि ते ह्रीं ओम इति श्रीमार्कण्डेयपुराणे श्रावणिकमनन्तरे देवीं महात्म्ये शक्रादिस्तुतिर्नाम चतुर्थोऽध्यायः। हरे नमः। अथ पञ्चमोऽध्यायः। अस्य श्री उत्तरचरित्रस्य रुद्र ऋषि महासरस्वती देवता अनुष्टुप् छन्द भीमाशक्ति ब्राह्मणे बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। ध्यानं घण्टाशूलहलानि शङ्खमुशले चक्रं धनुषायकम् हस्ताब्जै दधतीं धनन्तविलसत् सीतासुतुल्ये पर्वं गौरीदेहसमुद्भवं त्रिजगतामाधारभूतं महा पूर्वामन्त्रसरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम्। ॐ क्लीं ऋषिर्वाच पुरा शुम्भनिशुम्भाभ्यं मशुराभ्यं सचीपतेः त्रैलोक्ये यज्ञभागश्च हृतामदबलाश्रयात् तावेव सुरतं तद्वदधिकार तथैन्दवं कौबेरमथयम्यं च चक्राते वरुणस्य च तावेवापनद्वि च चक्रतो बह्निकर्म च ततो देवाविनिर्धूता भ्रष्टराज्या पराजिता हृताधिकारस्तिर्दशास्ताभ्य सर्वे निराकृता महासुराभ्यं तां देवी सस्मरन्ते पराजितम् ते अस्माकं वरो दत्तो यथापत्सु स्मृताखिला भवतां नाशीच्छामि तत्क्षणा परमपदा यतः कृत्वा मते देवा हिमवन्तं नागेश्वरं जग्मुस्तत्र ततो देवी विष्णुमाय परतुष्टुभो देवाऊचु नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृते भद्रायै नियता पर्णता स्मताम् रौद्रायै नमो नित्यायै गौरै धात्र्यै नमो नमः ज्योत्सन्नै चन्द्ररूपिण्यै सुखायै सततं नमः कल्याण्यै परिणतां बुद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूर्तं लक्ष्म्यै सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूर्मायै सततं नमः अतिसौम्यतिरौद्रायै नतः तस्यै नमो नमः नमो जगत्प्रतिष्ठायै दिव्यै कीर्त्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दितः नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनित्ये विधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तीक्ष्णरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शरणारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्व
सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इंद्रियाणामधिष्ठात्रे भूतानां चाखलेषु भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः। चित्तिरूपिणे कृष्णमेतद्व्याप्यस्था जगत् नमस्तस्यै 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 नमो नमः। स्तुतासुरे पूर्वमविष्टसंशय तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा न शुभहेतुरेश्वरे शुभानि भद्राण्यभियन्तु चापदः। यासां प्रथम तो ददैत्यतार्पितैरस्माभिरीशात् सुरैर्नमस्यते। यस्मृता तत्क्षणमेव हन्ति न सर्वापदो भक्तिविनम्रमूर्तिभिः। ऋषिर्वाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्ययो तो हि जाह्नव्यं नृपनन्दनः। साब्रवीतन्सुरान् शुभ्रोभवद्विष्टुतेऽत्र कः शरीरकोशतस्तस्य समुद्भूता प्रविच्छुवा तोत्रं ममैतत्क्रियते शुम्भदैत्य निराकृतै देवैः समेते समारे निशुम्भेन पराजितैः। शरीरकोशतस्तस्य पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते। तस्यापि निर्गतायां तु कृष्णवत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया। ततंबिका परम रूपम बिभ्राणं सुमनोहरं ददर्श चन्नमुण्डश्च बिरतौ शुम्भनिशुम्भयो। ताभ्य शुम्भाय चाख्यातादिव सुमनोहरा काप्यस्त्रीमहाराजा भाषयन्ति हिमाचलं। नैव तादृक्वचिद्रूपं दृष्टकेन चिदुत्तमं ज्ञायतां काप्यसौ देवी गृहीतं चासुरेश्वरा। त्रिरत्नं मतिचार्वङ्गी धोतयन्ति दिशस्त्विषा सात्तिष्ठन्ति दैत्येन्द्र तां भवान् द्रष्टुमर्हति। यनि रत्नानि मणये गजस्वादिनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भ्रान्ति ते गृह्य। ऐरावत समानीतो गजरत्नं पुरन्दरात् पारिजातस्तरुश्चायं तथैव चैसर्वाहयः। विमानं हंससंयुक्तमेतत् तिष्ठति तेङ्गणे रत्नभूतमिहानीतं यदा सिद्धे दशोद्भुतं। निधिरेश महापद्मं महासमानीतो धनेश्वरात् किञ्जल्किनी ददौ चाब्धि मालामम्लानपङ्कजं। छत्रं ते वारुणं गेह काञ्चनस्रावितिष्ठतिः तथा यशन्दन बरो ये पुरासित प्रजापतेः। मृत्युरुत्क्रान्त्या नाम शक्तिरिषत्वया हृता पाशसलिलराजस्य भ्रातुस्तव परिग्रह्य। निशुम्भशब्दजातश्च रसमस्ता रत्नजातः बन्हिरोऽपि ददौ तुभ्यमग्निशौचे तवाससे। एवं दैत्येन्द्ररत्नानि समस्तान्यहृतानि ते स्त्रीरत्नमे सकल्यानि त्वया कस्मान्न गृह्यते। ऋषिर्वाच निशम्यसि वच शुम्भश्च तदा चन्नमुण्डये प्रेषयामास सुग्रीवं दूतं देव्या महासुरम्। इति चेति च वक्तव्यस्सागत्वा वचनान् मम यथा चाभ्यथ सम्प्रीता तथाकारयतया लघु। स तत्र गत्वा यत्रास्ते शैलदेशे तिशोभने सा देवी तां ततः प्राह लक्ष्मं मधुरया गिरः। दूतोवाच देवी दैत्येश्वरः शुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सखा समीहागतः। अव्याहताग्रे सर्वासु ये सदा देवयोनिषु निर्जिताखिलदैत्यैः सयदा शृणो सतत्। मम त्रैलोक्यमखिलं मम देव वशानुगा यज्ञभागानहं सर्वान् उपासनामि पृथक् पृथक्। त्रैलोक्ये वररत्नानि मम वश्यन्निशिष्यत तथैव च गजरत्नं च हत्वं देवेन्द्रवाहनं। क्षीरदमथमद्भुतमश्वरत्नं मम अपरे उच्चैः सर्वसं संज्ञा तत्प्रणिपत्यसमर्पितम्। येनि चान्यानि देवेषु गन्धर्वेषु च रत्नभूतानि भूतानि तानि मयि एव शोभने। स्त्रीरत्नभूततं देवी लोके मन्यहमहे बहिं सा त्वमस्मानुपागच्छ एतो रत्नभुजो वयम्। मामवामनुजं वापि निशुम्भमुरविक्रमं भजन्तं चञ्चलापाङ्गे रत्नभूता शिवै यतः। परमैश्वर्यमतुलं प्राप्स्यते मत्परिकरात् एतद्बुद्धसमालोच्य मत्परिकरोतां व्रजः। ऋषिर्वाच इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रा एतं धारिते जगत्। देव्युवाचः सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदितं। त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः। किं तत्र यत्प्रतिज्ञातं मिथ्या तत्कृते कथं सुरतामलबुद्धिस्त्वात् प्रतिज्ञाया कृता पुरः। यो मां जयति संग्रामे यो मे दर्पव्यापोहति यो मे प्रतिबलो लोके स मे भर्ता भविष्यति। तदा गच्छतु शुम्भोऽत्र निशुम्भो अमाशुरा मां जित्वं किं चिरणात्र पाणिकृणातु मे लघो। दूतोवाच अवलिप्तासि मयि त्वं देवी ब्रूहि ममागता त्रैलोक्ये कपुमास्तिष्ठे दग्रशुम्भनिशुम्भयो।
अन्येषामपि दैत्यानां सर्वे देवा न वै युधे तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्रीत्वमेकिकः इन्द्रादयः सकला देवस्तस्तुल्ये सनसंयुगे शुम्भादीनां कथं तेषां स्त्रीपर्यस्य सम्मुखं सतं गच्छ मयैवोक्ता पाशुषुं मनुष्युम्भयो केशाकर्षणनिर्धोता गौरवामगमिष्यसि देव्युवाचः एवमेतद् बलि शुम्भो निशुम्भश्चाति वीर्यवान् किं करोमि प्रतिज्ञामि यदनालोचिता पुरः शतं गच्छ मयोक्तं ते यदि तत्सर्वमादृतः तदा तस्य सुरेन्द्राय शतं युक्तः करोतु तत् ओम इति श्रीमार्कण्डेयपुराणे श्रावणिकमनन्तरे देवी महात्म्ये दिव्यद्युतसंवादो नाम पञ्चमोऽध्यायः। हरे नमः। अथ षष्ठोऽध्यायः। नागाधीश्वरभिश्चरां फणिफणोत्तम सरोरत्नावलीं वासोदेहलतां दिवाकरनिभं नेत्रातरयद्भासितां मालाकुम्भकपालनीरजकरां चन्द्रार्कचूडां परं सर्वज्ञेश्वरभैरवाङ्गनिलयं पद्मावतीं चिन्तये। ओम ऋषिर्वाच इत्यकर्णे वचो दिव्य सदतो मर्षपूरिता समाचष्टसमागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्ये वाकर्ण्य सुरयाटतः सक्रुद्धः प्रादैत्यानामधिपः धूम्रलोचनः हेदुम्रालोचनाशु त्वं स्वसैन्ये परिवारितः तामनय बलात् दृष्ट्वा केशाकर्षणविह्वलः तत्परित्राणदः कश्चिद्योतिवतिष्ठते परः सहन्तव्यमरो वापि यच्च गन्धर्वे एव वा। ऋषिर्वाच तेन ज्ञप्तस्ततः शीघ्रः सदैत्यो धूम्रलोचन बिल्तषष्ठसहस्राणां मशूराणां द्रुतं ययौ सदृष्ट्वा तं ततो देवी तुयिनाचलसस्थितं जगादोच्चैपर्याहीति मूलं शुम्भनिशुम्भयो न चेत्प्रत्याद्धवति मद्वर्तारमुपैष्यते ततो बलन्नयम्ये स केशाकर्षणविह्वलां देव्युवाच दैत्येश्वरेण बलपरिहितो बलवान् बलसंवृतः बलन्नेषि मामेव तथा किं ते करोम्यहम्। ऋषिर्वाच इत्युक्तः सव्यधावता मशूरो धूम्रलोचन हुङ्कारेणैव तं भस्मसाच्चकाराम्बिका ततः अथ क्रुधमहासैन्यं मशूराणां तथाम्बिका बवर्ष सायकैस्तीक्ष्णैः तथा शक्तिपरश्वतैः ततो दूतशतः कोपात् कृत्वा नादं शुभैरवं पपातसुरसेनाय सिंहदेव्या सुवाहना काश्चित् करप्रहारेण दैत्यनाशेन चापरान् आक्रम्य चादरेणान्यं सजगान महासुरान् केषाञ्चित् पाटयामास नखैकोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्न बाहुशिराश कृतास्तेन तथा परे पपौ च रुधिरं कुष्ठं धन्येषां दूतकेसरा क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरणं देभ्यः वाहनेनातिकोपिना श्रुत्वा तामसुरा देभ्यः निहतं धूम्रलोचनं बलं क्षयितकेशं देवी केसरिणां ततः चुकोपदैत्यधिपति शुम्भप्रस्फुरिताधरा आज्ञापयामास चतौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्डबलै बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समन्वितं लघु किशस्वाकृशबद्भावा यदि वा संशयो युधि तदा शेषयुधैः सर्वैरसुरैः विनिहन्यताम् तस्य हतायं दुष्टायं सिंहे च विनिपात्ते शीघ्रम् आगम्यतां बद्धं गिरितं तामथाम्बिकाम् इति श्रीमार्कण्डेयपुराणे श्रावणिकमनन्तरे देवी महात्म्ये शुम्भनिशुम्भ सेनानि धूम्रलोचन वधो नाम षष्ठोऽध्यायः। हरे नमः। अथ सप्तमोऽध्यायः। ध्यानं ध्यायं रत्नपीठे शुक्लपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्ग्रिसरोजे सकलधरं वल्लकीं वादयन्तीं कल्वाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रं मातङ्गीं शङ्खपात्रं मधुरमधुमदं छिद्रकोद्भा शिवालम्। ओम ऋषिर्वाच आज्ञप्तास्ते ततो दैत्यश्चण्डमुण्डपुरोगमा चतुरङ्गबलोपेता यैरभ्युदतायुधा यदृशुस्ते ततो देवी मिषद्वासा व्यवस्थितान् सिंहस्य शैलेन्द्र शृङ्गे महति काञ्चने ते दृष्ट्वा तं समादातुम् उद्यमं चक्रुरुद्धता आकृष्टा चापसीधारास्तथान्ये तत्समीपगा तथा कोपं चकारोच्चैरम्बिका तानरेण प्रति कोपेन तस्य वदनं वशीवर्णमभूत् तथा बिल्कुटे कुटिलास्तस्य ललाटफलकाद्धृतं कालीकरालवदन विनिष्क्रान्तशिपाशिनी विचित्रखट्वाङ्गधरा नरमाला विभूषणः द्वीपिचर्मपरिधान शुष्कमांसातिभैरवः अतिविस्तारवदन जिह्वालनभीषण निमग्ना रक्तनयना नादापूरितदिङ्मुखा सा वेगेन विपतिता घातयन्ती मासुरान् सैन्यतत्रसुरारेणामवच्छेद तद्बलम् पाषिणिग्राहिङ्कुशग्राह्यो धघण्टा समन्वितेन समदायकहस्तेन मुखे चिच्छेववारणान् तथैव योधतुरागैरथ सारथिनः सह निक्षेप्यक्तदर्शनैश्चर्वयन्त्यति भैरवम् एकं जग्राह केशेषु गिर्वायामथ चापरं पादेनाक्रम्य चैवान्यमूढसन्निमबोधयेत्
तैमुक्तानि च शस्त्राणि महास्त्राणि तथासुरै मुखेन जग्रहारुषा दर्शने मतितान्यपिः बलिनां तद्बलं सर्वमसुराणां दुरात्मनां मुमर्दा भक्ष्यस्तान्यनन्याचाताडयेत् तथा वशिना निहता केचित् खट्वङ्गताडिता जग्मुविनाशमसुरा दन्ताग्राभिहतास्तथा क्षणेन तद्बलं सर्वमसुराणां निपातितं दृष्ट्वा तं चण्डभिदुद्रावं तां कालीमतिभीषणां शरवर्षे महाभीमे भीमक्षितं महासुराम् छादयामास चक्रैश्च मुन्नं क्षिप्तैः सहस्रशः तानि चक्राण्यनेकानि विषमाणानि तन्मुखं बभूर्यथार्कबिम्बानि शुबहुनि घनोदरं ततो जहासा तिरोषा भीमं भैरवनादिनी काली करालवक्त्रान्तर्दुर्दशदर्शनोज्ज्वला उत्थाय च महासिंह देवी चण्डमधावता गिरित्वा तस्य केशेषु शिरस्तेन शिनच्छिनत् अथ मुन्नभ्यदावतं दृष्ट्वा चण्डनिपातितं तमपि पातयेद् भूमौ साखड्गाभिहितं वृषा अथ शेष ततः सैन्य दृष्ट्वा चण्डं निपातितं मुण्डं च सुमहावीर्ये दिशवेजे भयातुरं शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्रचण्डताः स समीश्वरमभ्येत्य मया तवात्र परितौ चन्नमुण्डौ महापशु युद्धयज्ञस्वयं शुम्भं निशुम्भं च हनिष्यसि उवाच तावानितौ ततो दृष्ट्वा चन्नमुण्डौ महासुरौ उवाच काली कल्याणी ललितं चण्डिकावचः यस्माच्चन्नं च मुण्डं च गृहीत्वा तमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यति ओमिति श्रीमार्कण्डेयपुराणे श्रावणिकमनन्तरे देवी महात्म्ये चन्नमुण्डवधू नाम सप्तमोऽध्याय। हरे नमः। अथ अष्टमोऽध्याय ध्यानम् अरुणाकरुणातरङ्गिताक्षं घृतपाशङ्कुशबाणचापहस्तं मणिमादिभिरावृतं मयूखैरहमित्येव विभावये भवानीम्। ओमृषिर्वाच चण्डे च नियते दैत्ये मुण्डे च विनिपातिते बहुलेषु च शून्येषु चैतेषु सुरेश्वरा ततकोपपराधीनश्चित्तशृम्भप्रतापवान् उद्योगः सर्वसैन्यानां दैत्यानामधिदेशः अद्य सर्वसबलै दैत्यः षडशीतिहृदायुधः कम्मुना चतुरशीति नियन्तु सबलै वृतः कोटिभिर्यणि पञ्चाशत् सुराणां कुलानि वै शतयं कुलानि धर्माणां निर्गच्छन्तु मम ज्ञेया कालका दौर्दा मौर्य कालकेयस्तथासुरः युद्धाय सजनीयन्तु आज्ञेय त्वरिता मम इत्यज्ञप्य सुरपति शुम्भभैरवसा निर्दया महासैन्ये सहस्रै बहुविवृता आयन्तं चण्डिकां दृष्ट्वा तत्सैन्यमतिभीषणं जशुने पूरयामास धरणे गगनान्तरं ततः सिंहमहानादम् अतीव कृतवान् नृप घण्टाशून्यतन्नादम् अम्बिका चोपगृह्णयत् धनुर्जयसिंहघण्टानां नादा पूरितदिमुखा निनादै भीषणे काले जिज्ञे विस्तारिताननः तं निनादमुपश्रुते दैत्यसैन्य चतुर्दशं देवी सिंहस्तथा काली सर्वशय परिवारिता एतस्मिन्नन्तरे भूप विनाशाय सुरदिशां भवायामरसिंहानां मतिवीर्यबलान्वितः वर्मेशागो विष्णुनः तथेन्द्रस्य च शक्तयः शरीरे निष्क्रम्य तद्रूपै चण्डिकां ययौ यस्य देवस्य द्रौपं यथा भूषणवाहनं तद्वदेव हि तत्शक्तिरसुरानुयद्माययौ हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलो आयाता ब्रह्मणा शक्ति ब्रह्मणि साविधीयते माहेश्वरीवृषारूढा त्रिशूलवरधारिणी महाहिबलया प्राप्ता चन्द्रलेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना यद्दुमव्ययौ दैत्यनम्बिका गुहरोपिणी तथैव वैष्णवी शक्ति गरुणोपरिषत्ता शङ्खचक्रगदा साङ्गखड्गहस्ताभिपायौ यज्ञे वाराहम् अतुलं रूपं या विवृतो हरे शक्तिशापेयौ तत्र वाराहि विवृतितनुं नारसिंहि नृसिंहस्य विवृति सदृशं वपुः प्राप्त तत्रष्टाक्षेपक्षिप्तनक्षत्रसंहते वज्रास्त तथैवेन्द्रि गजराजौ परिषिता प्राप्त सहस्रनयन यथा शक्रस्तथैव सः तथा परिवृतस्ताभिरीशानो देवशक्तिभिः हन्यतामसुरा शीघ्र मम प्रीत्याह चण्डिकाम् ततो देवी शरीरात्तो विनिष्क्रान्तातिभीषणः चण्डिका शक्तिरत्तुग्रा शिवा शतनिनादिनी सा चाह धूम्रजटिला मीशानामपराजिता दूत त्वं गच्छ भगवन् पाशुशुम्भनि शुम्भय ब्रूहि शुम्भनि शुम्भं च दानवावति गर्वितौ ये चान्येतान्वास्तत्र युद्धाय समुपस्थिता त्रैलोक्यमिन्द्रलाभातां देवा सन्तु हविर्भुजा यूयं प्रयात पातालं यदुजीवितुमिच्छता बलाबलेथ पादः चद्भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तो मत्शिवास्पृशिते नवा यतो नियुक्तदौतेन तया देव्या शिवा स्वयं शिवदूतेति लोकस्मिंस्ततः सा ख्यातिमागता तेऽपि श्रुतवचो देव्यः सर्वख्यातमासुरा
अमर्षापुरिता जग्मु यत्र कात्यायी निष्ठिता ततः प्रथममेवाग्रे सर्वशक्तिष्टिभिष्टिभिः बवर्षरुद्रता अमर्षस्तां देवी मुमरारये साचतन परितन बाण शूलशक्ति परशुदन चिच्छदा लीलयाद्माता धनुमुक्तै महेशभिः तस्य कृते तथा काली शूलपात विदारितन खट्वाङ्गपतिताश्चारिन् कुर्वन्ति व्यचरत्तदः कमण्डलुजलाक्षेप हतवीर्यन् हतौजसः ब्रह्मणिश्चक्रो शत्रुनि येन स्मधावति माहेश्वरतिर्शूलेन तथा चक्रेण वैष्णभिः दैत्यञ्जघान कौमारी तथा शक्त्यतिकोपना इन्द्रिकुलिशपातेन शतशो दैत्यदानवा पेतुविदारिता पृथिव्यां पुरुदिरौगा पर्वलक्षिणः तुण्डापराण विध्वस्तं द्रष्टा गच्छतवच्छस बाराहमृतनेपतश्चक्रेण च विदारिता नखै विदारिताश्चान्यन् प्रचयन्ति च महाशूरं नारसिंहि च राजौ नादपूर्णदिगम्बरः चन्दट्टहासरशूरा शिवदूत्या विदूषिता पेतुपृथ्वीं सवतिस्ताश्चखादार्थसा तदा इति मातृगणं कुर्दं मर्दयेन्द्रं महासुरान् दृष्टाभ्युपायविविधैर्यशुदेवारिशैनिकः पलायन प्राण दृष्ट दैत्यन्मातृगणार्दितं यद्दुमोऽभ्यायौ कुरुधो रक्तबीजो महासुरा रक्तबिन्दुरेदा भूमौ पततस्य शरीरतः समुत्पततिमेदिन्न तत्प्रमाण तदासुरा युविदेश गदा पाणिरिन्द्रशक्त्या महासुरा ततश्चन्द्रशो वज्रेणः रक्तबीजमताडयत् कलिशेन तस्यासु बहुशुश्रावशोणितं समुतस्थु सतो योधास्तद्रूपास्तपराक्रमः यावन्तः पत्तास्तस्य शरीराक्तकविन्नवहं तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमः तेचापि दुस्तत्र पुरुषा रक्तसंभवा समं मातृभिरत्युग्रः शस्त्रपातातिभीषण पुनश्च वज्रपातेन क्षतमस्य शिरो यथा वनभवः रक्तपुरुषस्ततो जातः सहस्रशः वैष्णवी समरे चैनं चक्रणभिजगानः गदया ताडयमस नृतमसुरेश्वरम् वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवै सहस्रस्य जगद्व्याप्तं तत्प्रमाणे महाशूलै शक्त्या जघनकौमारी बाराही च तथाशिना माहेश्वरी त्रिशूलेन रक्तबीजं महाशूरं स चापि गदया दैत्य सर्वा एव वाहनत् पृथक् मातृकोपशमाविष्टो रक्तबीजं महाशूरः तस्य बहुधा शक्तिशूलादिभिर्भुवे पपातयवो रौतौघस्तेन सञ्चतसोऽसुरः तश्च शूराक्षरसम्भूतैरसुरैः सकलं जगद्व्याप्तमासि ततो देवा भयेन्मा जग्मुरुत्तमं तन्विषण्णसुरं दृष्ट्वा चण्डिका प्रसत्तुरा उवाच कालिचामुण्डे विस्तीर्णं वदनं कुरु मत्शस्त्रपातसम्भूतान् रक्तबिन्दुर्महासुरान् रक्तबिन्दुर्परिचित्थत्वं वक्तृणानेन वेगिना वत्स्यन्ति चरणैर्तदुत्पन्नं महासुरः एवं मे सख्यं दैत्यं क्षीणरक्तो गमिष्यति वत्स्यमाणस्तु यच्चोग्रा न चोत्पश्यति चापरे इत्युक्त्वा तं ततो देवी शूलेनाभिजगानतं मुखेन कालिजगृहे रक्तबीजस्य शोणितं ततो सा वा जगानाथ गदया तत्र चण्डिकः न तस्य वेदना चक्रे गदा पातल्पिकामपि तस्य देहात्तु बहुशुश्रावशोणितं एतस्तत्तद्वक्त्रेण चामुण्डा सम्प्रतिच्छति मुखे समुद्गता यस्य रक्तपातन महासुरास्ताश्चखादथ चामुण्डा पपौ तस्य तु शोणितं देवी शूलेन वज्रेण बाणैरशिभिरिष्टिभिः जघानं रक्तबीजं तं चामुण्डा पितशोणितं सपातमयि पृष्ठे शस्त्रसंसमाहतः निरक्तश्च महिपाल रक्तबीज महासुर ततस्ते अर्षमतुलमवापुष्टिदशानिर्भः तेषां मातृगणो जातो नरता श्रृङ्मदोद्धता ओम इति श्रीमार्कण्डेय सार्वणिकमन्वन्तरे देवीमात्म्ये रक्तबीजवधो नामाष्टमोऽध्याय। हरये नमः। अथ नवमोऽध्यायः। ध्यानम्। ॐ बन्धुककाञ्चननिभं रुचिराच्छमालं पाशङ्कुशौचवरदं निजबाहुदण्डै बिभ्राणमिन्दुसकलाभरणं त्रिनेत्रं मर्धाम्बिकेशमनिशं वपुराश्रयामि। ॐ राजोवाच विचित्रमिदमाख्यातं भगवन् भवता मम दिव्यश्चरितमाहात्म्यं रक्तबीजवधाश्रितम् भूयेच्छमहं सर्तो रक्तबीजे निपातिते चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः। ऋषिर्वाच चकार कोपमतुल रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतशून्येषु चाहवे हन्यमानं महासैन्यं विलोक्यमर्षमुद्वहन् अभ्यधावन्निशुम्भोऽथ मुख्ययासुरसेनयः तस्सगर्तस्तथा पृष्ठे पार्श्वश्च महासुरा संदष्टौ टपुटा कुरुडः हन्तु देवीमुपाययुः आजगामः महावीरे शुम्भोऽपि सबलैर्वृता निहन्तु चण्डिका कोपात् कृत्वा युद्धतु मातृभिः ततो युद्धमति वासि दिव्यशुम्भनिशुम्भयोः सरवर्षमति बोग्रं मेघयोरिव वर्षतोः
चिच्छदास्तथरास्ताभ्यं चण्डिका सुसरत्करे ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरो निशुम्भो निशितं खड्गं चर्मचातायेष परो आताण्ड्यं नृसिंहं दिव्यं वाहनमुत्तमम् ताडिते वाहने देवी क्षुरपीडनाशिमुत्तमं निशुम्भस्य सुतिच्छेवात् कर्मचाप्यष्टचन्द्रकं छिन्ने चर्मणि खड्गे च शक्तिचिक्षेपशोऽसुर तामप्यस्यति चक्रे चक्रणाभिमुखागतं कोपाद्मतु निशुम्भूथ शूलं जग्रहदानव आयतं मुष्टिपातेन देवी तच्चाप्यचूर्णयेत् आविद्यथ कदाशोऽपि चिक्षेपा चण्डिकां पलते सापि देवी त्रिशूलेन भिन्ना भस्मत्वमया गता ततः परशो अष्टं तमयन्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघैरपातयत भूतले तस्मिन् निपतिते भूमौ निशुम्ये भीमविक्रमे भ्रातर्यतीव सकृद्ध परियौ हन्तुमम्बिकं सरथस्तथात्युच्च गृहीता परमायुधे भुजरष्टाभिरतुलै व्यपशेष बभौ नभः तमयन्तं समालोक्य देवी सङ्घमवादये जशब्दचापे धनुष चकारातीव दूषहं पूरयामास ककुभो निजघण्टासुनेन च समस्तदैत्यसैन्यानां तेजोबलविदायिना ततः सिंहमानादय त्यजिते भमाहमदय पूरयामास गगनं कम तथैव दिशो दश ततः काले समुत्पत्ते गगनं क्षेमताड़येत् कराभ्यं तन्निनादेन प्रलक्षणास्थितिरोहिता असम शिवं शिवदूती चकारः तैशब्रैरष्ट्रेषु शिवं कोपं परं ययौ दुरात्मतिष्ठति व्याजहारम्बिका यदा तदा जयत भीतं देवैराकाशसस्थित शुम्भेनागति अशक्ति मुक्तज्वालाति भीषणा आयन्ति बनिकूटा बासा निरस्ता मोहोल्कया सिंहनादेन शुम्भस्य व्यक्तं लोकत्रयन्त्रम् निर्गतनिशनो घोरो जितावानवनीपते शुम्भमुक्तच्छरान् देवी शुम्भस्तत्परिताच्छरान् चिच्छिदशुसरैरुग्रैः शतशोथसहस्रश ततः सा चण्डिका कुरुडासुरेणाभिजगानतं तत्सतदाभियत भूमौ मूर्छितो निपपातः ततो निशुम्भसम्प्राप्य चेतना मातकारमुप आजगानशरै देवी कालिके शरण्यं तथा पुनश्चकृत बहूनां महितदनुजेश्वर चक्रायुधेन दितिदश्छादयामास चण्डिकां ततो भगवती कुलदा दुर्गा दुर्गातिनाशिनी चिच्छिदातानि चक्राणि सुसरैः सायकास्ततान् ततो निशुम्भवेगेन गदामादाय चण्डिकम् अभ्यधावत वै हन्तुं दैत्यसेना समावृता तस्या पतते वासु गदां चिच्छिद चण्डिकात् खड्गेन शितधारेण सुतशूलं समाददे शूलयन्तं समायन्तं निशुम्भभौमरार्दनं हृदयबिभ्यतशूलेन वेगवेद्येन चण्डिका भिन्नस्य तस्य शूलेन हृदयन्निशीर्तो बरः महाबलो महावीर्ये तिष्ठति पुरुषो वदन् तस्य निष्क्रामतो देवी परस्य सुनवत्ततः शिरश्चिच्छिदखड्गेण ततो सावपतद्भुवि ततः सिंहश्चखादोग्रं द्रष्टचूर्णशिरोधरान् वसुरास्ततः काली शिवदूती तथा परन् कौमारीशक्तिनिर्भिन्ना केचुन्यसु महासुरा वर्णपर्णे मन्त्रपूतेन त्वेनान्ये निराकृता माहेश्वरत्रिशूलेन भिन्नपेतु तथा परे बारायितुण्डघातेन केचित् चूर्णीकृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्या कृता वज्रेण चन्द्रहस्ताग्र विमुक्तेन तथा परे केचित् बीनेशुरशुरा केचिन्नष्टा मोहाहवात् वच्चिताश्चापरे काली शिवदूती मृगाधिपै ओम इति श्रीमार्कण्डेय पुराणे श्रावणिकमनन्तरे देवी महात्म्ये निशुम्भवधो नाम नवमोऽध्यायः। हरये नमः। अथ दशमोऽध्यायः। ध्यानम् उत्तप्त हेमरुचिरं रविचन्द्रबह्ने नेत्राधनुसरयुतङ्कुशपाशशूलं रम्ये भुजैश्च तरति शिवशक्तिरूपं कामेश्वरीं हृदिं भजामि धृतेन्दुलेखाम्। ॐ ऋषिर्वाचः निशुम्भं नियतं दृष्ट्वा भ्रातरं प्राणसंमितं हन्यमानं बलं चैव शुम्भक्रुद्धोपरिवचः बलाबले पादुष्टे तुम्मं दुर्गे कर्ममयवः अन्येषां बलमाश्रिते युध्यसे यतिमानिनिः। देव्युवाच एकैवाह जगत्यत्र द्वितीयका मम परा पश्यतां दुष्टमय्येव विशन्ते मद्विभूतया ततः समस्तता देव्य ब्रह्मणि प्रमुखालयं तस्य देव्यस्तनौ जग्मुरेकैवासि तदाम्बिका। देव्युवाचः अहं विभूत्या बहुवीर्यरूपयिता स्थिता तत्संमितं मह्यैक्यवतिष्ठम्य ज्योतिरो भव। ऋषिर्वाच ततः पर्ववृते युद्धं दिव्यशुम्भस्य च उभयो पश्यतां सर्वदेवानामसुराणां च दारुणं सर्ववर्षसितैः शस्त्रैः तथास्त्रैश्चैव दारुणैः तयुद्धमुद्भूय सर्वलोकभयङ्कुरं दिव्यन्यस्त्राणि शतशो मुमुचे यन्यथाम्बिका भवन् च तानि दैत्यं राष्ट्रपत्रिघातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरे भवन् च लीलये भोग्रह हुङ्कारोच्चारणादिभिः ततः सरस्वती देवीं माच्छादयत सोऽसुरा सापि तत्कुपिता देवी धनुच्चिच्छिवचेषुभिः
जिन्ने छिन्ने धनुष दैत्येन तथा शक्तिमथा ददे चिच्छेदते देवचक्रेण तामप्यस्य करे स्थितः तथा खड्गमुपादाय सतचन्द्र च भानुमत् अभ्यधावत् देवी दैत्यनामधिपेश्वरः तस्य पत्लैव सुखड्गं चिच्छेद चण्डिका धनुमुक्तशितैर्बाणैः चर्मचार्ककरामलम् हताशो सतदा दैत्य छिन्नधर्माभिसारथे जग्राह मुद्गरं घोरम् अम्बिकानि धनदत्ता चिच्छिदादपतस्तस्य मुद्गरं निश्चितैः तथापि सभ्यधावतं मुष्टिमुद्धम्य वेगवान् समुष्टिपातयामास हृदये दैत्यपुङ्गव दिव्यस्तं चापि सा देवी तलेनूरश्यताळे तलप्रहाराभियतो निपपातमहीतले सदैत्यैराज सहसा पुनरेव तथोत्थिता उत्पत्ते च मिररोहोच्चै देवी गगनमास्थिता तत्रापि शनिराधार निवेदयतेन चण्डिका नियुद्धं खेतता दैत्यश्चण्डिका च परस्परं चक्रतो प्रथमं सिद्धा मुनिविस्मयकारकं ततो नियुद्धसूचिरं कृत्वा तेनाम्बिका सह उत्पात्ते भ्रमयामास चित्सेपधरणी तले सचिप्तो धरणी प्राप्य मुष्टिमुद्धम्य वेगितः अभ्यधावत तदुष्टात्मा चण्डिकानिधनेच्छयः तमयन्तं ततो देवी सर्वदैत्यजनीश्वरं जगत्यापातयामास भित्त्वा शूलेन वक्षसे सगताशुपपातुर्व्या देवी शूलाग्रविच्छत चालयन् सकलं पृथ्वीं शाब्दद्वीपासपर्वतं तथा प्रसन्नमखिलं हति तस्मिन् दुरात्मनिः जगत्स्वास्थ्यमतीवाप निर्मल चाभोन्नभ उत्पात मेघशुल्काये प्रगशास्ति संययुः सरितो मार्गवाहिन्यस्तथा शस्त्रप्रपातितेः ततो देवगणाः सर्वे हर्षानिर्भरमानसा बभूनियते तस्मिन् गन्धर्वो ललितं जगो अवादयंस्तथैवन्ये पुनर्निर्तो चाप्सरो गणः बहु पुण्ये तथा वातास्य प्रभो बुद्धिवाकरा जलुश्चाग्नेः शान्तः शान्ताद्दिग्धनितः सुना इति श्रीमार्कण्डेय पुराणे श्रावणिकमनन्तरे देवीमात्म्ये शुम्भवधू नाम दशमोऽध्यायः। हरये नमः। अथ एकादशोऽध्यायः। ध्यानं बालारविद्युतिबिन्दुकिरीटं तुङ्गकूचां नयनत्रययुक्तं स्मेरामुखीं वरदाङ्कुशपाशभीतिकरं प्रपदे भुवनेशीम् अमरेशिर्वाच देव्याति तत्र महासुरेन्द्रेशेन्द्रासुरा बह्निः पुरोगमस्तम् कात्यायनीं तुष्टभूरिष्टलाभाद् विकासि वक्त्राब्जविकासिताशा देवी प्रपन्नार्तिहरे प्रसीद मातर जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमेश्वरी देवी चराचरस्य आधारभूता जगतस्तमेका मयि स्वरूपेण यतस्थितांसि कापं स्वरूपस्थितया त्वयैतदाप्ययते कृष्णमलङ्गवीर्याम् त्वं वैष्णवी शक्तिरनन्तवीर्यां विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत् त्वं वै प्रसन्ना भूमुक्तिहेतुः विद्या समस्ता तव देवी भेदा स्त्रिया समस्ता सकला जगत्सु त्वयैकया पूरितमं मयैतत् का ते स्तुति तव्यपरा परोक्ते सर्वभूतयदा देवी स्वर्गमुक्तिप्रदायिनी त्वं सुता स्तुतये का वा भवन्तो परमुक्तये सर्वस्य बुद्धिरूपेण जनस्य हृदयस्थिते स्वर्गापवर्गदे देवी नारायणी नमस्तुते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्य परतौ शक्ते नारायणी नमस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते सृष्टिस्थितिविनाशानं शक्तिभूते सनातने गुणाश्रये गुणमये नारायणी नमस्तुते शरणागतनिरार्थ परित्राणपरायणे सर्वस्यति हरे देवी नारायणी नमस्तुते हंस संयुक्त विमानस्ते ब्रह्मणीरोपधारणे कौशाम्बाचार्यके देवी नारायणी नमस्तुते त्रिशूलचन्द्राहि धारे महावीरशभवाहिनी माहेश्वरी स्वरूपेण नारायणी नमस्तुते मयूराकुक्कुटावृते महाशक्तिधारे नगे कौमारी रूपशस्ताने नारायणी नमस्तुते शंखचक्रगदा सांग गृहीता परमायुधे प्रसिद्ध वैष्णवी रूपे नारायणी नमस्ते गृहीतोग्रमहाचक्रे दृष्टोद्धृतवसुन्धरे ब्राहारूपिणी शिवे नारायणी नमस्तुते नृसिंहरूपेण उग्रेण हन्तु दैत्यं कृतोद्धमे त्रैलोक्ये तरणसंहिते नारायणी नमस्तुते किरीटिनी महावज्रे सहस्रनयनोज्ज्वले वृत्रपुराणहरे चन्द्र नारायणी नमस्ते शिवज्योतिषरूपेण हतदैत्ये महाबले घोररूपे महाराभे नारायणी नमस्ते द्रष्टाकरालवदने शिरोमाला विभूषणे चामुण्डे मुण्डमथने नारायणी नमस्ते लक्ष्मीलज्जे महाविद्ये शरदे पुष्टिशदे ध्रुवे महारात्रि महाविद्ये नारायणी नमस्तुते मेदे सरस्वती बारे भूति वाव्रवितामसे नीयते तुम प्रसिद्धेशे नारायणी नमस्तुते
सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयभ्यस्त्राणो देवी दुर्गे देवी नमस्तुते एतते भद्रं सौम्यं लोचनत्रयभूषितं पातु न सर्वभीतिभ्यो कात्यायनी नमस्तुते ज्वलाकरालमत्युग्र मत्स्यसासुरशोधनं त्रिशूल पातु नो भीते भद्रकाली नमस्तुते नीलस्थित तेजं से सोनिया पुरेया जगत सागंता पातु नो देवी पापेभ्यो न सुतानि भः अश्रिकशापङ्कचर्तितस्य करोज्ज्वल शुम्भाय खड्गो भवतु चण्डिके त्वं नताभयम् रोगान् शेषानपहंसि तुष्टा रुष्टा तु कामान् सकलान्नभीष्टान् त्वमश्रितानां न विपन्नराणां त्वमश्रिताय श्रयतां पर्यन्ते एतत् कृतम् एतत् कदं त्वयाद्धान् धर्मद्विषां देवी महासुराणां रूपैरनेकैः बहुधात्मूर्ति कृत्वाम्बिके तत्परकरोति कन्या विद्यासु शास्त्रेषु विवेकदीपे स्वाद्येषु वाक्येषु चकातुदन्या ममत्वगर्तेऽतिमहान्धकारे विभ्रामयेत्ते तदतीव विश्वम् रक्षंसि यत्रोग्रविशाश्च नागा यत्रारयोदस्यु बलानि यत्र दावानलो यत्र तथाब्धिमध्ये यत्र स्थिता तुं परिपासि विश्वम् विश्वेश्वरे त्वं परिपासि विश्वं विश्वात्मिकं धारयसीति विश्वम् विश्वेश वन्दा भवति भवन्ति विश्वाश्रया ये त्वयि भक्तिनम्रा देवी प्रसीद परिपालयन्नोरिभते नित्य यथासुरा वसुरा वदादनैव श्रद्धा पापानि सर्वजगतां प्रसोम्नयसु उत्पातपाकजनितास्तमोपसर्गन् प्रणतानां प्रसिद्धत्वं देवी विश्वार्तिहारिणि त्रैलोक्ये भाष्यामीड्ये लोकानां वरदा भवां देव्युवाच वरदहं सुरगणां वरं यन्मनसस्ततं वृणोद्धुं परीक्षामि जगतामुपकारकं देवाऊचुः सर्वबाधप्रशमनं त्रैलोक्ये सकलेश्वरे एवमेव तया कार्यमस्मद्वैरिविनाशनं देव्युवाच वैवस्वते अन्तरे प्राप्ते अष्टविंशतिमे युगे शुम्भनिशुम्भश्चैवान्ये उत्पश्यते महासुरौ नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्तौ न शिष्यमि विन्ध्याचलनिवासिनिः पुनरप्यतिरौद्रेणारूपेण पृथ्वीतले अवतीर्य हनिष्यामि वैप्रचितास्तु दानवान् वच्यन्तस्तथानुग्रान् वैप्रचितान् महासुरान् रक्तदन्ता भविष्यन्ति दारिमी कुसुमोपमः ततो मां देवता स्वर्गे मर्त्यलोके च मानवास्तुवन्तो व्याहरिष्यन्ति सततं रक्तदन्तिकां भूयश्च शतवार्षिक्या मनाविष्टा मनम्बसि मुनिभिः ससुधा भूमौ समविष्यमि योनिजः ततः सतनेत्राणां निरीक्षिष्यामि यन्मुनिन् कीर्तयिष्यन्ति मनुजा शताक्षीमिति मां ततः ततोऽहमखिलं लोकमात्मदेह समुद्भवै वरिष्यामि सुराशाकैराविष्टे प्राणधारकै शाकं भरति विख्याति तदा यस्म्यहं भुवि तत्रैव च वदिष्यामि दुर्गमाख्यं महासुरं ततो दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षंसि वचिष्यामि मुनिना त्राणकारणात् तदा मम मुनये सर्वे तुष्यन्त नम्रमूर्तये भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदा अरुणाक्षत्रलोके महाबाधा करिष्यते तदाहं भ्रमरमरूपं कृत्वा सङ्कटसर्पदं त्रैलोक्यस्य हितार्थाय वदिष्यामि महाशूरं भ्रमरेति च मम लोकस्तदा तोष्येति सर्वतः इत्थं यदा यदा बाधदानवोत्था भविष्यति तदा तदावतीर्यहं करिष्यामि ऋषंक्षयम् इति श्रीमार्कण्डेयपुराणे श्रावणिकमन्वन्तरे देवीमात्म्ये दिव्यस्तोत्रे नामैक एकादशोऽध्याय। हरे नमः। अथ द्वादशोऽध्यायः। विद्युद्धामसमपर्वां मृगपतिस्कन्धस्थितां भीषणं कन्याभिकरवालखेटविलसद्हस्ताभिरासेवितं हस्तैश्चक्रगदाशिखेटविशिखं स्थापं गुणं तर्जनीं बिभ्राणमनलात्मिकं शशिधरं दुर्गं त्रिनेत्रं भजे। देव्युवाच यभिस्तवश्च मम नित्यं दृश्यते यसमाहिता तस्यहं सकलं बाधं न शमिष्यामि संशयं मधुकैटवनाशं च महिषासुरघातनं कीर्तयिष्यन्ति एतद्वद्वदं शुम्भनिशुम्भयो अष्टम्यं व चतुर्दश्यं नवम्यं चैकचेतसः श्रोष्यन्ति चैव ये भक्ता मम माहात्म्यमुत्तमं न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्थान चापदः भविष्यन्ति न दारिद्र्यं न चैवेष्टवियोजनम् शत्रुतो न भयं तस्य दर्शितो वा न राजतः न शस्त्रान्नतो योगः कदाचित् सम्भविष्यते तस्मान् ममैत माहात्म्यं पठितव्यं समाहिते श्रोतव्यं च सदा भक्त्या परं स्वस्त्यैनमितत् उपासर्गान् शेषास्तु महामारी समुद्भवं तथा तिर्विधमुत्पापं माहात्म्यं समयेन मम यत्र एतत् पठ्यते सम्यक् नित्यमायतने मम सदा न तद्विमुच्यमि सान्निध्यं तत्र मे स्थितम्
बाली प्रदाने पूजयमङ्कारमोत्सवे सर्वम्य सर्वमवचरतमुच्चार्यं श्रव्यमेव च जानता जानता वापि बलि पूजा तथा कृतं प्रतिशिष्यमहं प्रत्य बह्न्योम तथा कृतं शरत्काले महापूजा कीर्ते यच वार्षिके तस्य ममेतत् माहात्म्यं श्रुतं भक्तिसमन्वितः सर्वबाधापि निर्मुक्तधन्य सुतान्वितः मनुष्य मत्प्रसादेन भविष्यन्ति न संशयः श्रुतामोऽयति महात्म्यं तथा चोत्पतये शिवा पराक्रमं च युद्धेषु जायते निर्भये पुमान् विपव संशयं यन्ति कल्याणं च उपपद्यते नन्दते च कुलं पुंसां महात्म्यं मम शृण्वतां शान्तिकरमणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु महात्म्यं शृणुयान् मम उपसर्गसमं यन्ति ग्रहपीडाश्च दारुणा दुःस्वप्नं च निवृद्रष्टं सुस्वप्नम् उपजायते बालग्रहविभूतानां बालनं शान्तिकारकं सङ्गाता वेद च निर्णयं मैत्रिकारणमुत्तमं दुर्वृत्ता नाम शेषाणां बलहानिकरं परं रस्यभूत पिशाचानां पठनादेव नाशनं सर्वं ममैतत् महात्म्यं मम सन्निधिकारकं पशुपुष्पार्घदौ पश्च गन्धदीपस्तथोत्तमै विप्राणां भोजनैर्होमै प्रोक्षणैः हिरानीशम् अन्यश्च विविधैः भोगैः प्रदानैः वत्सलनिर्णया कीर्तिर्मे कीर्ते सास्मिन् सकृशो स्वचरते श्रुते श्रुतं हरते पापानि तथारोग्यं परिच्छते रक्षा करोतु भूतेभ्यो जन्मना कीर्तनं मम युद्धेषु चरितं यन्मे दुष्टदैत्यनिवारणं तस्मिन् श्रुतवैरकृतं भयं पुंसा न जायते युष्माभिस्तुतयो यश्च यश्च वर्माशिवे कृतः वर्मणा च कृतास्तास्तु परिच्छन्तो शुभां मतिं अरण्ये प्रान्तरे वापि दावाग्नि परिवारिताम् दस्युभिर्वृता शून्यगृहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तभिः राज्ञे कुरुतेन च गेप्तो वन्दे वन्दगतो विवाह आगुणितो वा तेन स्थितपोते महार्णवे पतत्सु चापि शस्त्रेषु संग्रामे वृषदारुणे सर्वबाधासु घोरासु वेदनाभ्यर्थितोऽपि वा स्मरन् ममैतच्चरितं तरुर्मुच्यत सङ्कटात् मम पर्वः स्याद्दस्यवो वैरिणस्तथा दुरादेव पलायन्ते स्मरच्चरितं मम ऋषिर्वाच इत्युक्त्वा स भगवती चण्डिका चन्नविक्रमः पश्यतामेव देवानां तत्रैवान्तर्धीयत तेऽपि देवानिरातङ्का स्वाधिकारान् यथा पुरः यज्ञभागभुजा सर्वे चक्रुभिः निहतारया दैत्यश्च दिव्यनिहते शुम्भदेवरिपौ युधे जगद्विद्वस्निं तस्मिन् महुरे तुलविक्रमे निशुम्भे च महावीर्यस्य शापातलमाययु एवं भगवती देवी सान्निध्यपि पुनः पुनः शम्भुये कुरुते भूपजगतः परिपालनं तये तन्मयते विश्वं शैविश्व प्रसूयते सायचित च विज्ञानं तुष्टारिद्धि परिच्छते व्याप्तं तये सकलं ब्रह्माण्डं मनुजेश्वरं महाकाले महाकाले महामारी स्वरूपया शैवकाले महामारी शैवसृष्टि भवत्यजा स्थिति करोति भूतानां शैवकाले सनातनी भवकाल निर्णम शैव लक्ष्मीहृदय प्रदागृहे शैव भावे तथा लक्ष्मी विनाशाय उपजायते हे स्तुता संपूजिता पुष्पैधोपगन्धादिभिस्तथा ददाति वित्तं पुत्राश्च मतिं धर्मे गति शुभम् इति श्रीमार्कण्डेयपुराणे श्रावणिकमनन्तरे देवीमात्म्यं फलश्रुतिर्नाम द्वादशोऽध्यायः। हरये नमः। ॐ दिव्यै नमः। अथ त्रयोदशोऽध्यायः। बालार्कमण्डलभासं चतुर्बाहु त्रिलोचनं पाशङ्कुशबरा भीतिधारयन्ति शिवं भजे। ॐ ऋषिर्वाच एतते कथितं भूपं देवीमात्ममुत्तमम् एवं परमसा देवी दैवीयेतं धारते जगत् विद्या तथैव क्रियते भगवद्विष्णुमयीयते त्वमेशवश्यश्च तथैव निर्विवेकिनः मह्यन्ते मयिताश्चैव मोहमिष्यति चापरे तामुपैहि महाराज शरणं परमेश्वरीम् आराधिता सैव नृणां भगवत्स्वरूपवर्गदः। मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सुरथः स नराधिप पणिपत्य महाभाग तमिलषि शशितप्रदं निर्विणातिमत्वेन राज्यपहरणेन च जगाम शततपसे सचवश्यो महामुने सदर्शनार्थमुम्बाय नदीपुलिन संस्थितः सचवश्यो तपस्तेपे देवी सूक्तं परं जपन् तो तस्मिन् पुलिने दिव्य कृतमूर्तिमहिमयीम् अर्हणाचक्रतुस्तस्य पुष्पधूपाग्नितर्पणे निराहारो यताहारो तन्मनस्को समाहितौ गलतुष्टौ बलि चैव निजगात्राशिकुचितम् एत एव समराधयेतोस्त्रिभिर्वर्षयितात्मनो परितुष्ट जगद्धात्री प्रत्यक्ष अपराचण्डिका दिव्य उवाच यत्परार्थट्य त्वया भूप त्वया च कुलनन्दन मतस्तत्प्रापितं सर्वं परितुष्ट ददामि तत्। मार्कण्डेय उवाच ततो बभ्रे निरपो राज्ये ममिवरशून्यजन्मनि अत्रैव च निजं राज्यं हतशत्रुबलं बलात् सोऽपि वैश्य ततो ज्ञानं बभ्रे निर्विणमानसा ममेत्यहमिति राज्ञः प्राज्ञ संगविच्युतिकारकं देव्युवाचं स्वल्पैराविनिर्पत्ते स्वराज्ये प्राप्स्यते भवान् हत्वा रिपुनस्कृतं तव तत्र भविष्यते मृतश्च भूय सम्प्राप्य जन्मदेवा विवशतः श्रावणिको नाम मनर्भवान् भुवि भविष्यते हे वैश्यवर्य त्वया यश्च वरस्वन्त विवञ्चितः त्वं परेच्छामि संसिद्धे तव ज्ञानं भविष्यति। मार्कण्डेय उवाच
इति तत्त्वतैर्देवी यथाभिलषितं वरं बभूर्वान्तर्हिता सद्यो भक्तयता ब्रह्मविष्टुता एवं दिव्यवरं लब्धः सुरथः क्षत्रियर्षभः सूर्यजन्मसमासाद् श्रावणी भविता मनु एवं दिव्यवरं लब्ध्वा सुरथः क्षत्रियर्षभः सूर्यजन्मसमासाद् श्रावणी भविता मनु क्लीं ओम इति श्रीमार्कण्डेयपुराणे श्रावणिकमनन्तरे देवीमात्म्ये सुरथ वैश्यवरप्रधानं नाम त्रयोदशोऽध्यायः। हरये नमः।